ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ सप्तमोऽध्यायः। ऋषिर्वाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता युयुरभ्युद्यतायुधाः तदृशुस्ते ततो देवीमीषद्दास्यां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समातातुमुद्यमं चक्रुरुद्यताः अकृष्टचापासिधरा तथान्ये तत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मशीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपचर्मपरिधाना शुष्कमांसाति भैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीनमभक्षयत तद्बलम् पाश्निग्राहाङ्कुशग्राही योधुघण्टा समन्वितान् समादायैकहस्तेन मुखे तिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैः शर्वयन्ति भैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमुपोधयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राह रुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां महात्मनां ममर्धभक्षयच्चान्यानन्यांश्चात्ताडयात्तदा असिना निहताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणान्निपातितं दृष्ट्वा चण्डोऽभिदुद्रावन्ताङ्कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः चादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबहूनि घनोधरं ततो जहाजातिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरसेनासिनाच्चिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डन्निपातितं तमप्यपातयद्भूमौ सा खड्गाभिहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डन्निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टः समिश्रमभ्येत्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिर्वाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावशः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सप्तमः। जगदम्बार्पणमस्तु।